ஸ்ரீ குருபியோ நம அனைவருக்கும் நமஸ்காரம் இன்று தைஸ்வாதி நமது அனைத்து வேண்டுதல்களையும் விருப்பங்களையும் நிறைவேற்றி தரும் ஒரு அதி அற்புதமான ஸ்தோத்திரம் ஸ்ரீ லட்சுமி நரசிம்மரை பிரார்த்தித்து பவிஷ்யோத்ர புராணத்தில் பிரகலாதனால் சொல்லப்பட்ட ஸ்ரீ லட்சுமி நரசிம்ம ஹதயம் ஸ்தோத்திரம் பாராயணம் செய்யலாம் இன்று தை சுவாதி அடுத்தது தை அமாவாசியின் பரவுள்ளது இதை சொல்வதால் காசி மற்றும் ராமேஸ்வரத்தை தரிசித்த பலனை இது தரும் மேலும் ஆயிரம் அஸ்வமேதங்கள் மற்றும் நூறு வாஜ்பேயங்கள் செய்த பலனை இது தரும் என்பதில் சந்தேகமில்லை இது அனைத்து வேதங்கள் மற்றும் அனைத்து கடவுள்களின் மந்திரங்களின் ராஜாவாக உள்ளது நாம் எந்த பலனை அடைய விரும்புகிறோமோ அது இந்த மந்திரத்தால் வழங்கப்படும் என்றும் தொன்னூற்றி ஆறு தர்ப்பணங்கள் எனப்படும் சன்னவதி செய்யாதோரும் அதன் பலனை இதனால் பெற முடியும் மேலும் பித்ருக்களின் ஆசைகளையும் முழுமையாக பெற்றுத்தரவல்லது இந்த ஸ்தோத்திரம் இது நமது பலஜென்ம பாபத்தை கர்மாவின் சுமையை குறைக்க வல்லது முக்திக்கு வழிவகுக்கும் இது நரசிம்ம மந்திரத்தின் அரசன் என்றும் கருடனை

பாராயணம் செய்வதுண்டு இதை சொல்லி பலன் பெற்றோர் பலர் அதிர்ஷ்டம் உள்ளவர் மட்டுமே இதை படிக்க கேட்க முடியும் ஏனெனில் நரசிம்மர் இதை சொல்லும் தனது பக்தர்களால் மகிழ்ந்திருக்கும் போது அவர்களுக்கு இந்த உலகில் நல்ல இன்பமான வாழ்வையும் இறுதியில் முக்தியையும் தருகிறார் அப்படின்னு இதோட பலஸ்ருதி சொல்றது இதை காலை மதியம் மாலை என மூன்று வேளை மற்றும் குறிப்பாக சனிக்கிழமைகளில் படித்தால் எல்லா இடங்களிலும் நீங்களே வெற்றி பெறுவீர்கள் வெற்றி நிச்சயம் எவர் எதை நினைக்கிறாரோ அவர் அதை

रण्यासः ॐ श्रीलक्ष्मीनरसिंहाय अङ्गुष्ठाभ्यां नमः ॐ वज्रणकाय तर्जनीभ्यां नमः ॐ महारूपाय मध्यमाभ्यां नमः ॐ सर्वतोमुखाय अनामिकाभ्यां नमः ॐ भीषणाय कनिष्ठिकाभ्यां नमः ॐ वीराय करतलकरपृष्ठाभ्यां नमः हृदयन्यासः ॐ श्रीलक्ष्मीनृसिंहाय हृदयाय नमः ॐ वज्रणकाय शिरसि स्वाहा ॐ महारूपाय शिखाय वषट् ॐ सर्वतोमुखाय कवचाय ॐ भीषणाय नेत्रत्रयाय वौषट ॐ वीराय अस्त्राय पट अत ध्यानम् ॐ सत्यं ज्ञानेन्द्रियसुखं श्रीराम्बोनिधिमद्यगं योगारूढं प्रसन्नास्यं नाणाभरणभूषितं महाचक्रं महाविष्णुं त्रिनेत्रं च पिनाकिनं श्वेताकिवासं श्वेताङ्गं सूर्यचन्द्रादिपार्श्वगम् श्रीनृसिंहं सदा ध्यायेत्कोटिसूर्यसमप्रभम् अथ मन्त्रः ॐ नमो भगवते नरसिंहाय देवाय नमः अत हृदयस्तोत्रं श्रीनृसिंहः परब्रह्म श्रीनृसिंहः परशिवः नृसिंहः परमो विष्णुः नृसिंहः सर्वदेवता नृशब्देनोच्यते जीवसिंहशब्देन च स्वरक तयोरैक्यं श्रुतिप्रोक्तं यः पश्यति स पश्यति नृसिंहदेव जायन्ते लोकास्तावरजङ्गमाः नृसिंहेनैव जीवन्ति नृसिंहे प्रविशन्ति च नृसिंहो विश्वमुत्पाद्य प्रविश्य तदनन्तरं राजभिक्षुस्वरूपेण नृसिंहस्य स्मरन्ति ये नृसिंहात् परमं नास्ति नृसिंहं कुलदैवतं नृसिंहभक्ता ये लोके ते ज्ञानिनमितीरिताः विरक्ता दयया युक्ता सर्वभूतसमीक्षणाक न्यस्तसंसारयोगेन नृसिंहं प्राप्नुवन्ति ते माहात्म्यं यस्य सर्वे अपि वदन्ति निगमागमाः नृसिंहः सर्वजगतां कर्ता भोक्ता न चापरक नृसिंहो जगतां हेतुः बहिर्याय अवलम्बनक मायया वेदितात्मा च सुदर्शनसमक्ष वासुदेवो मयातीतो समप्रभ निर्मलो निरहङ्कारो निर्मल्यो यो निरञ्जनः सर्वेषां चापि भूतानां हृदयाम्भोजवासकः अतिश्रेष्ठः सदानन्दो निर्विकारो महामतिः चराचरस्वरूपी चराचरनियामकः सर्वेश्वरः सर्वकर्ता सर्वात्मा सर्वगोचरः नृसिंह एव यः साक्षात् प्रत्यगात्मान संशयः केचिन्मूढा वदन्त्येवम् अवतारमणीश्वरं नृसिंहपरमात्मानं सर्वभूतनिवासिनं तस्य दर्शनमात्रेण सूर्यस्यालोकवद्भवेत् सर्वं नृसिंह वेति सङ्ग्रहात्मा सुदुर्लभः नारसिंहः परं दैवं नारसिंहो जगद्गुरुको नृसिंहेति नृसिंहेति प्रभाते ये पठन्ति च तेषां प्रसन्नो भगवान् मोक्षं सम्यक् प्रयच्छति ओङ्कारेभ्यश्च पूतात्मा ओङ्कारैकप्रबोधितः ओङ्कारो मन्त्रराजश्च लोके मोक्षप्रदायकः नृसिंहभक्ता ये लोके निर्भया निर्विकारका तेषां दर्शनमात्रेण सर्वपापैः प्रमुच्यते सकारो जीववाचि स्यादिकारः परमेश्वरः हकाराकारयोरैक्यं महावाक्यं ततो भवेत् ओङ्कारजा प्रेतमुक्तिः काश्यामरणं तथा नृसिंहस्मरणादेव मुक्तिर्भवति नान्यता तस्मात् सर्वप्रयत्नेन मन्त्रराजमिति ध्रुवं सर्वेषां चापि वेदानां देवतानां तथैव च सर्वेषां चापि शास्त्राणां तात्पर्यं नृहरौ करौ श्रीरामतापनीयस्य गोपालस्या पितापिनक नृसिंहतापनीयस्य कलां नार्कतिषोडशीं श्रीमन्मन्त्रमहाराज नृसिंहस्य प्रसादतक श्रीनृसिंहो नमस्तुभ्यं श्रीनृसिंहः प्रसीद मे नृसिंहो भगवान् माता नृसिंहः पिता मम नृसिंहो मम पुत्रश्च नरकात्रायतेयतः सर्वदेवात्मको यश्च नृसिंहः परिकीर्तितः अश्वमेधसहस्राणि वाजपेयशतानि च काशीरामेश्वरादीनि फलान्यपि निशम्य च यावत्पलं फलं समाप्नोति तावदाप्नोति मन्त्रतः त्यश्च करणी यावती तृप्तिरिष्यते पितॄणां तावती प्रीतिः मन्त्रराजस्य जायते अपुत्रस्य गतिर्नास्ति इति स्मृत्या यदीरितं तत्तु लक्ष्मी नृसिंहस्य भक्तिमात्रा वगोचरम् सर्वाणि तर्कमीमांसाशास्त्राणि परिहाय वै नृसिंहस्मरणाल्लोके तारकम् भवतारकम् अपारभववाराब्धौ सततं पततां नृणां नृसिंहमन्त्रराजोऽयं नाविको भाष्यते बुधैः यमपाशेन बद्धानां पङ्गुं वैतिष्ठतां नृणां नृसिंहमन्त्रराजोऽयं ऋषयः परिकीर्तितः भव सर्पेण दंश्राणां विवेकगतचेतसाम् नृसिंहमन्त्रराजोयं गारुडो मन्त्र उच्यते अज्ञानतमसामृणां मन्दवद्भ्रान्तचक्षुषां नृसिंहमन्त्रराजोऽयं प्रयासं परिकीर्तितः तापत्रयाग्निदग्धानां चायासंश्रयमिच्छतां नृसिंहमन्त्रराजश्च भक्तमानसपञ्जरम् नृसिंहो भास्करो भूत्वा प्रकाशयति मन्दिरम् मन्दिरं वेदान्तवनमध्यस्था हरिणीमृगयिष्यते नृसिंहनीलमेघस्य सन्दर्शनविशेषतः मयूरा भक्तिमन्तश्च नृत्यन्ति प्रीतिपूर्वकम् अन्यत्र निर्गता मातरं परिलोकय यता यता हि तुष्यन्ते नृसिंहस्यावलोकनात् श्रीमन् नृसिंहपादाब्जं नत्वा रङ्गप्रवेशिता मदीयबुद्धिवणिता नटी नृत्यतिसुन्दरी श्रीमन् नृसिंहपादाब्ज मधुपीत्वा मदोन्मतः मदीया बुद्धिमालोक्य मूढा निन्दन्ति माधवं श्रीमन् नृसिंहपादाब्ज रेणुं विधि सुभक्षणं चित्तहंसोऽयं मनोवश्यं न याति मे श्रीनृसिंहः पितामह्यं माता नरकेसरी वर्तते ताबुवौ नित्यं रौवहं परियामि वै सत्यं सत्यं पुनः सत्यं नृसिंहशरणं मम अहोभाग्यम् अहोभाग्यं नारसिंहको गतिर्मम श्रीमन् मे हृदये सदा वर्ततां वर्ततां नित्यं दृढभक्तिं प्रयच्छ मे नृसिंहतुष्टो भक्तोऽयं भुक्तिं मुक्तिं प्रयच्छति नृसिंहहृदयं यस्तु पटे नित्यं समाहितः नृसिंहत्वं समाप्नोति नृसिंहः सम्प्रसीदति त्रिसन्ध्यं यः नित्यं मन्दवारे विशेषतः राजद्वारे सभास्थाने सर्वत्र विजयी भवेत् यं यं चिन्तयते कामं तं तं प्राप्नोति निश्चितम् इहलोके शुभान् कामान् परत्र च पराङ्गितम् इति भविष्योत्तरपुराणे प्रह्लादकथितं श्रीलक्ष्मीनसिंहृदयस्तोत्रम् सम्पूर्णं श्रीगुरुभ्यो नमः हरिः ओम्